स्त्रीनागकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च
वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं
ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु
वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदम् ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदम् ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदम् ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः
क्रोधबीजस्तु कीलकः देवतानागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदम् ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदम् ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु
नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः
सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा। कर्कोटको नेत्रयुगं कपिलः कर्णयुग्मकं। वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः। उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम्। मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु। वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः। तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः। महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः। उत्तरे कम्बलः पातु ईशान्यां नागभैरवः। ऊर्ध्वं चैरावतोऽधस्तात् नागभेतालनायकः। सदा सर्वत्र मां पातु नागलोकाधिनायकः। इति श्रीनागकवचं सम्पूर्णम्।